श्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। श्रीखण्डं चन्दनं दिव्यं गण्डादं सुमनोहरं विलेपनं सुरं श्रेष्ठ चन्दनं प्रतिगृह्यतामः। निःशब्दाबहोरात्रे पार्श्वे नक्षत्राणि रूपं शिवनो व्यक्तं महेश्वराणि काला मुम्मयि काला सर्वलोकं मयि काला। ओम देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दिशो जयि। मादा या फूल ले लीजिए, सभी देवी देवता का ध्यान कीजिए। ओम हरे ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। पयः पृथिव्यां पयोखदेषु पयो दिव्यान्तरिक्षे पयोधाः पयस्वतिः प्रतिशः सन्तु मह्यं विष्णोरराटमसि विशोः शरणपत्रस्थो विशो यस्योरसि विशो ध्रुवोऽसि वैश्रवमसि विश्ववे त्वा यज्ञदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवेन्द्रो देवता वरुणो देवता प्रिकदस्वा मरुता पृश्निमातरः सुभञ्जावानो विदते सुजग्मयः यज्ञे जिहवामनवः सूरचक्षसो विश्वेनो देवा अवसागमान्यः भद्रां कर्णेभिः शृणुयाम देवा भद्रं पश्येमार्षभिजत्रा असिरैरङ्गे तुष्टुवागुंससणो व्रियसे महि देवहितं जदायुः शतमिन्न शरदो अन्ति देवा जग्रान जग्राजरसं तनूनां मा पुत्रासो यत्र पितरो भवन्ति मानो मध्यारेखितायुगन्तोः अदितिर्द्योरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवा यदितिः पञ्चजना यदितिर्जातमदितिर्जनित्वं मध्योः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधे यतो यतः समीहसे ततो नो अभयं कुरु सन्न्यः कुरु प्रजाभ्यो भयन्य पशुभ्यः गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम याहमजानि कृपदमा त्वमजासि कृपदं अम्बे अम्बिकेयं बालिके नमानयधिकषणः ससदृकः सुभद्रिकां काम्पीलवासिनीं सिद्धि बुद्धि सहितार श्री मणगणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमा महेश्वराभ्यां नमः। बाणेरणगर्भेभ्यां नमः। शशिपुरन्द्राभ्यो नमः। माता पिता पितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। एतद् देवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धि बुद्धि सहितार श्रीमन्गणाधिपते नमः। श्री गुरुचरण कमलेभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। अखंड मंडलाकारं व्यापतं मेन चराचरं तत्पदं दर्शितं मेन तस्मै श्री गुरुवे नमः। श्री गुरुचरण कमलेभ्यो नमः। सुमुखस्य गजन्तस्य कपिलो गजकर्णक लंबोदरस्य विकटो विघ्ननाशो विनायक धूम्रकेतो गणाध्यक्षो भालचन्द्रो गजानन द्वादशैतानि नामानि अपठे शृणुयादपि विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटश्चैव विघ्नस्तस्य न जायते। शुक्लां वर्धनं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये अभिषेत्सात् सिद्ध्यर्थं पूजितो या सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम्। येषां हृदयस्थो भगवान् मङ्गलायस्तनो हरे। तदेव लगनां सुदिनां तदेव ताराबलं च द्रवलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते गृहगा स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजया। येषामिन्दिवरश्यामो हृदयस्थो जनार्दन। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धर। तत्र श्रीविर्जयो भूतिर्ध्रुवानीतिर्मतिर्मम। अनन्यासिन्तु यन्तु मामें जनाः परिपालते। तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। अस्मृते सकलकल्याणं भारतं व्यन्न जायते। पुरुषं तमजं नित्यं व्रजामि शरणं हरिं। सर्वेष्वारम्भ कार्येषु त्रयसि भुवनेश्वर। देवादि सन्तु न सिद्धिं ब्रह्मणे जनार्दन। वक्रतुण्ड महाकाय सूर्यकोटे समप्रभा। निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सिद्धि बुद्धि सहितार श्री मुनकनाधिपतये नमः। हाथ में फूल ले लीजिए। ओम शुक्लां ब्रह्म विचार सार परमा माध्यम जगत व्यापिनी वीणा पुस्तक धारणे वेदांत स्फटिक मालिकं विद्यते पद्मासने संसितां वंदे तां परमेश्वरे भगवते बोधे मृदां शारदां। बोलियो बोई विष्णु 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 श्रीमद् भगवतो महापुरुषस्य विष्णु राज्ञा पर्वर्त मानस्य अहनि द्वितीये पहरार्धे श्री श्वेत वाराह कल्पे वैवस्वत मणवंतरे अष्टाविंशति तमे कलयुगे कलि प्रथम चरणे भूलोके भारतवर्षे भारतखंडे आर्यावर्तैक देशांतर गते पुण्यक्षेत्रे गुजरात मंडमंडला स्थित गांधीनगर रंगमंच स्थाने भागीरथी गंगा जमुना अमुक भागे शुभ संवत्सरे 2083 संवत्सरे सिद्धार्थ नामावदः संवत्सरे। मासाणां मासोत्तमे मासे उत्तमे चैतमासे शुक्लपक्षे शुक्लायां तिथौ चौथ्यां तिथौ सूर्यवासरा नितायां काश्यप गोत्र उत्पन्नोहम। अपना नाम लीजिए। बोलिए पत्नी को हम अबलिस्सा पति हम। बोलिए, हाँ बोल लीजिए। बोलिए सपुत्रोहम सपुत्रियोहम सबांधवोहम सकुटुम्बोहम बिहार सांस्कृतिक मंडल समाजोहम मम आत्मनः श्रुति अस्मृति पुराणोक्त पुण्यफल प्राप्ति कामः कायिक वाचिक मानसिक ज्ञाता अज्ञात सकल दोष दूरी करणार्थम मम गृहे मम परिवारे मम समाजे बिहार सांस्कृतिक मंडल समाजे वृद्ध्यर्थम आरोग्यता प्राप्त्यर्थम आध्यात्मिक आधिभौतिक आधिभौतिक त्रिविधताप निवृत्ति अर्थम आयु आरोग्य ऐश्वर्यादि वृद्ध्यर्थम मम सपरिवारस्य जन्मकुंडल्यां वर्षकुंडल्यां ग्रहकुंडल्यां गोचरकुंडल्यां लग्न चतुर्थ अष्टम द्वादश कुरुग्रह शांति हेत्वर्थम 3 7 11 शुभग्रह प्राप्त्यर्थम महादशा अंतर्दशा प्रत्यंतर्दशा सूक्ष्मदशा मध्ये क्रूरग्रह दोष निवृत्ति हेत्वर्थम जनपत्र्यादि मध्ये अरिष्टग्रह वक्रीग्रह मार्गीग्रह अस्तग्रह दोष निवृत्ति हेत्वर्थम रंगमंच स्थाने 9 दिवसीय नवचंडी पाठ ब्राह्मण द्वारा त्रिब्राह्मण द्वारा कर्मणि शांगता सिद्ध्यर्थे तत्रादो अस्मिन् दिवसे चतुर्थ दिवसे आवाहित देवानां गणपति देवता वरुण देवता मोदादि खड्विनायक देवता षोडश मातृका देवी सूर्यादि नवग्रहादि मंडलस्य देवता कुलदेवी देवता पूजन अर्चन सप्तघृत मातृका देवी क्षेत्रपाल देवता चतुष्षष्टि योगिनी सर्वतोभद्र मंडलस्य देवता ब्राह्मण पूजन अर्चन संकल्पम महम करिष्ये कारिष्ये। गणेश जी पर चढ़ा दिए। ओम जय जाग्रतो दूरमुदयति देवं तदसतसतथैवैति दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु। फिर फूल ले लीजिए हाथ में, फूल लेके गणेश जी के ध्यान कीजिए। हरि ओम गजाननं भूतगणादिसेवितं कपितजम्बोफलचारुभक्षणं उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं। देवी प्रपन्नार्ते हरे प्रसीद प्रसीद मातर जगदखिलस्य प्रसीद विश्वेश्वरि वाहि विश्वं त्वमेश्वरी देवी चराचरस्य। ओम रिद्धि सिद्धि सोलह सहित कंकन विदेन ध्यान पुष्पम समर्पयामि। फूल ही चढ़ा दिए गणेश जी। फिर फूल ले लीजिए ऊपर वाले चावल वाले जो गणेश जी मोदादि खड्विनायक देवता के ध्यान के लिए। ओम नमो गणेभ्यो गणपतिभ्यो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यो नमो नमो गृषेभ्यो गृषपतिभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमः मोदादि खड्विनायक देवताभ्यो नमः। ध्यान पुष्पम समर्पयामि। छोड़ दिए। फिर फूल ले लीजिए, कलश का ध्यान कर लिए। ओम तद्वायामि ब्रह्मणा वन्दमानो सहसा जजमानो हर्वयमानो वरुणे हबोदरुसगं समानयायो प्रमोखे अस्मिन् कलशं साङ्गं स्वपरिवारं सायुधं सशक्तिकं आवाहयामि स्थापयामि पूजयामि ध्यान पुष्पं समर्पयामि। मुखे आचमन्यं समर्पयामि सर्वाङ्गे स्नानं समर्पयामि। पञ्चनद्यः सरस्वतीमपयन्तु स्रोतसः सरस्वती तु वञ्जता स्वदेशे भवत्सरितः। भक्त्या वा संस्मरे नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशे तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरा न च विघ्नभयं तस्य सर्वसिद्धिक्रमं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत गणपति स्तोत्रं षड्विर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टेभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ भूर्भुवः स्वं श्री गणेशाम्बिकाभ्यां नमः। ॐ शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते वस्त्रम्। ॐ यो वा सुवासा परिवेतयागात् सौ श्रेयान् भवति जायमानः तन्दिरास कव्यौनन्ति स्वाद्यो मनसा देव्यन्तः। वस्त्रो वस्त्रान्ते समर्पयामि। वस्त्रान्ते चन्दनं श्रीखण्डं चन्दनं दिव्यं गण्डातं सुमनोहरं विलेपनं सुरं श्रेष्ठ चन्दनं प्रतिगृह्यतामः। चलिए जल गिरा दिए। वस्त्रं समर्पयामि। वस्त्रदान्ते आचमन्यं जलं समर्पयामि। चंदन सभी जगह छोड़िए। ओम चंदनस्य महत्पुण्यं पवित्रं पापनाशनं आपदाहर्ते नित्यं लक्ष्मीर्वसतु सर्वदा। कुमकुमं कामना देव्यं कामना काम संभव कुमकुमेनाच्युतो देव अतः शान्ते प्रयच्छ मे। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। अच्युता च सुराश्रेष्ठा कुङ्कुमा च सुशोभिता माया निवेदया भक्त्या गृहाण परमेश्वरी गृहाण परमेश्वरी। ओम नमो विल्मने जगवचने च नमो वरुणे च वर्धने च नमः सुधाय सुसेनाय च नमो दुर्म्याय च अन्याय च कृष्णवे नमः। काण्डात् काण्डात् परोरन्ति परुखा परेश्वरी एवानो दुर्वे प्रतिसहस्रेण सदेन च वीरं च गुलालं च शोभा चन्दनमेव च विरुणाच्युतो देवता शान्ते प्रियक्षमे नमः। संभवाय च मयोभवाय च नमः। शङ्कराय च महेश्वराय च नमः। सीजाय च शिवचराय च नमः। त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव वन्दनात् मृत्योर्मुक्षीयमामृतात्। ॐ वनस्पतिरसोद्भूतो गन्ध्यादो गन्धोत्तमम् आगरं सर्वदेवानां धूपोऽयं प्रतिगृह्यता। चन्द्रमा मनसो जात चक्षुः सूर्यो अजायत श्रोत्राद्वायुस्य प्राणस्य मुखादग्निरजायत। चलिए हाथ धो लिए, प्रसाद लगा हुआ, प्रसाद छू दिए। ॐ वनस्पति रसोद्भूतो गन्धाढो गन्धोत्तममाग्रं सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाग्रापयामि दीपं दर्शयामि नैवेद्यं नैवेदयामि। हाथ धो लीजिए, समर्पयामि। हाथ धो करके प्रसाद छू दीजिए। हस्तो प्रक्षाल्य नैवेद्यं हरिओमाणा नाभ्यासीदन्तर्शगुं शेषोद्योः समवर्तताग्वृद्भ्यां भूमृजसः श्रोतार्थता लोकानल्पयन्य। एक और आगे है। फलेन फलितं सर्वं त्रैलोक्यं सचराचरं तस्मा फलप्रदानेन पूर्णा संत मनोरथ। जल गिरा दिए। भोजनान्ते आचमन्यं जलं सर्वभ्याम उत्सुध्यं तांबूलं पुंगी फलम दीजिए। पुंगी फल एक को पान डाल दीजिए सब में। पुंगी फलं दक्षिणाद्रव्यं समर्पयामि। हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः प्रतिरेकास्य सदाधारं पृथिव्यां देवां तस्मै देवाय विकापिदेम। विशेषर्घः रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक रक्षक भक्तानामभयंकर्ता त्राता भव भवार्णवात्। द्वे मातुरकृपा सिन्धो षण्मातुरग्रज प्रभो वरदस्तं वरं देहि वाञ्छितं वाञ्छितार्थदा वाञ्छितं वाञ्छितार्थदा। बोलिए अनेन, बोलिए अनेन विशेष अर्घेण गणेशाम्बिका भ्याम नमः विशेष अर्घम समर्पयामि। तीन बार गिराइए। नमो नमो भ्रातभ्यो भ्रातपति विश्वो नमो नमो गृषभ्यो गृषपति विश्वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमः। प्रार्थना कीजिए। ॐ गणानां त्वामिशं गणपति मुखं ग्रीष्पतिनुतं सुतं गौर्यालम्बोदर भवसि ताम्भोजरोचिरं नमामि पूजार्थं सकल जगताविघ्नसंनमं धो धो तद्दन्तखण्ड सकलसुरगणाद्रम्बरेषु प्रचण्ड सिन्दूराकीर्णगण्डप्रकटे विलसच्चारो चण्डीखण्डः गण्डस्थानान्तगण्डस्मरहर तनया कुण्डलीभूतशुण्ड विघ्नानां कालदण्डं च भवतु भवतां भूतये वक्रतुण्ड गणेशपूजनेन कर्मणा यन्यूनमधिकं कृतं तेन सर्वेण सर्वात्मा प्रसन्नो अस्तु सदा मम। विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय शुचियाज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। या श्री स्वयं सुकृतिनां भवनेश्वलक्ष्मी पापात्मनां कृतधियां हृदये सुबुद्धे श्रद्धा सतां कुलजनां प्रभवस्य लज्जा तां तां नता स्वपरिपालय देव विश्वम्। अन्य पूज्य श्रीमन्गणाधिपते नमः सिद्धि शुभलाभ सहितार्थाय प्रियंताम नमः। बोलिए गणेश जी महाराज की जय। गणेश जी बचाइए। फिर फूल ले लिए, मोदा जी खड़े विनायक देवता से प्रार्थना कर लिए। ओं लंबोदरं परमसुन्दरमेखदन्तं पीताम्बरं त्रणयनं परमं पवित्रम् उद्योदिवाकरनिभोज्ज्वलकान्तकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। अपां प्रिमोदादिखट विनायक देवताः प्रियन्तां नमः। सौप्रसन्नो भव वरदो भव सर्वदा। फिर फूल ले लीजिए, वरुण भगवान के ध्यान करते हुए प्रार्थना कर लीजिए। ओं कला कला हि देवानां दानवानां कला कला संहृता निर्मितोऽस्मात् कलशस्तेन कथ्यते। कलशस्य मुखे विष्णु कण्ठे रुद्रसमाश्रिता मूले तस्य स्थितो ब्रह्मा मध्ये मातृगणा स्मृता। कुच्छो तु सागरा सप्त सप्तदीप वसुन्धरा अर्जुनी गोमती चैव चन्द्रभागा सरस्वती कावेरी कृष्णवेणा च गंगा चैव महानदी तावती गोदावरी चैव माहेन्द्रे नर्मदा तथा नदास्य विविधा जाता नद्या सर्वस्तथा परा पृथिव्यां यानि तीर्थानि कलस्थस्थानि तानि वे सर्वे समुद्रसरितीर्थानि जलदानदा आयन्तु मां शान्त्यर्थ दूरीक्षयकारका। ऋग्वेदो यजुर्वेद सामवेदो अथर्वणा अंगैः सहिता सर्वे कलशं तु समाश्रिता। अत्र गायत्री सावित्री शान्ति पुष्टिकरी तथा आयन्तु मम शान्त्यर्थं दूरीक्षयकारक। ॐ नमो नमस्ते स्फटिकप्रभाय सुसेतुहाराय सुमंगलाय सुपाशहस्ताय शासनाय जलाधिनाथाय नमो नमस्ते। पाशवाणी नमस्तुभ्यं पद्मिनी जीवनायकाय यावत्पूजां करिष्यामि तावत् त्वं सन्निधो भव। प्रेम से बोलिए वरुण भगवान की जय, कुबेर भगवान की जय। ले लिए। ॐ वेदोधमसमप्रभां मृगपते स्कन्धासितां भीषणा कन्याभिकरवालकेटविलसहस्ताविरासेवितां हस्ते चक्रगदांसिकेटविशिख चापं गुणं तर्जने बिभ्राणमनलात्विकां शशिधरां दुर्गां त्रिनेत्रां भजे। गौरी पद्मा सती मेघा सावित्री विजया जया देवसेना स्वासोधा मातरो लोकमातरा दृष्टि पुष्टि तथा तुष्टि आत्मना कुलदेवता गणेशेनाधिकायता पीडत पूजत षोडश षोडश मातृका दिव्ये नमः कुलदेवे नमः। ध्यान पुष्पं समर्पयामि। यहाँ पे ओं कृष्णेन रजसा वर्तमानो निवेशयन्नामृतं च हिरण्येन सवितारथेन देवो यानि भुवनानि पश्यन्। ओं भूर्भुवः सूर्याय नमः। ध्यान पुष्पं समर्पयामि। चलय ब्रह्मा मुरारि त्रिपुरान्तकारे भानुश्री विश्वबुधस्य गुरोः शुक्रो राहु केतवे सर्वे ग्रहाः शान्तिकरा भवन्तु। ओं वाद्य वाद्यं समर्पयामि, हस्तोर्घं समर्पयामि, मुखे आचमन्यं समर्पयामि, सर्वांगे शाणं समर्पयामि। पंचामृत ओं पंचनद्यः सरस्वतीमपयान्तु स्रोतसः सरस्वती तु पंचधासो देशे भवसरितः। ओं शुद्धबालः सर्वशुद्धबालो मणिबालस्तया श्वेता श्वेताक्षोरुणस्ते रुद्राय वसुपते कर्णाजामाय वलिता रुद्राणभोरूपाः पार्जन्याः। फलेन फलितं सर्वं त्रैलोक्यं सचराचरं तस्मा फलप्रदानेन पूर्णा सन्तु मनोरथा। एक इधर रख दीजिए। चलिए सब कुछ चढ़ा दिए सब। हाँ ओं त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं मारुवारुकमिव नमः संभवाय च मयो भवाय च नमः शंकराय च मस्कराय च नमः शिवाय च शिवतराय च नमः। सीतन्तर्जगुंसे समवर्तताभ्यां भूमिस्रोत्रातथा लोकान् कल्पयन्। जल गिरा दिए। भोजनान्ते आचमनं जलं श्रव्याम शुद्ध्यं ताम्बूलं पुंगी फलं दक्षिणा द्रव्यम समर्पयामि। वहाँ भी जल गिराइए, फूल लेके हाथ जोड़ कर प्रार्थना कर लीजिए। ओ फूल ले लिए। ओ हरात्मजं चतुर्बाहो वारणस्य महोदर प्रसन्नो भव मह्यं तं गौरीपुत्र नमस्तुते। ब्रह्माणि कमलेन्दु सौम्य वदना माहेश्वरी लीलया कौमारी रिपुदर्शन करी चक्रायुधा वैष्णवी बाराही घन घोर घर घर मुखे चैन्द्रे च वज्रायुधा चामुण्डा गणनाथ रुद्र सहिता रक्षन्तु नो मातरा। मुखे ते ताम्बूला नयन जुगले काजल कला ललाटे काश्मीरा बिलसति गले मुक्ति कलता स्फुरत् काञ्ची साटी पृथुरटि तटे हाटिकमयि भजामि त्वां गौरी नगपति किशोरीमभिलता। सर्वाबाधा विनिर्मुक्तो धन्य धान्य सुतान्विता मनुष्यो मत्प्रसादेन भविष्यन्ति न संशया। शरणागतिनाथ परित्रायण परायणे सर्वस्याति हरे देवी नारायणी नमस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयस्राहिणो देवी दुर्गे देवी नमस्तुते। महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी हरिप्रिये नमस्तुभ्यं नमस्तुभ्यं दयानिधे। पांपति गोदस्माटिका दिव्य नमः प्रियंताम नमः। सौप्रसन्नो भव वरदो भव सर्वदा। फूल ले लिए, नवग्रह देवता से प्रार्थना कर लिए। सूर्य मान समान बढ़ाते रहे चंद्र शीतल मन हर साते रहे। सूर्य मान सम्मान बढ़ाते रहे चंद्र शीतल मन हर साते रहे। मंगल मंगल कार्य करा रहे मंगल मंगल कार्य कराते रहे। बुद्धि बुद्धि विवेक बढ़ाते रहे बुद्धि बुद्धि विवेक बढ़ाते रहे। गुरु गुरु से ज्ञान दिलाते रहे सूर्य मान सम्मान बढ़ाते रहे। गुरु गुरु से ज्ञान दिलाते रहे सूर्य मान सम्मान बढ़ाते रहे। सुख सुख समृद्धि बढ़ाते रहे सुख सुख समृद्धि बढ़ाते रहे। शनि कालों से हमको बचाते रहे शनि कालों से हमको बचाते रहे। राहो विजयी सगरो कराते रहे केतु ध्वजा पताका लहराते रहे। सूर्य मान सम्मान बढ़ाते रहे चंद्र शीतल मन हर्षाते रहे। आयुष वेतं च तथा सुखं च धर्मार्थ लाभं बहुपुत्रतां च शत्रु च यमराजस्य पूजितां च तुष्टाग्रहा क्षेमकरा भवन्तु। वामदेव सूर्यादि मंडल देवता प्रियंताम नमः। प्रेम से बोलिए सूर्य नारायण भगवान की जय। चलिए जल गिरा दीजिए एक बार दोनों जगह। मंगलम भगवान विष्णु मंगलम गरुड़ध्वजा मंगलम पुंडरीकाक्ष मंगलाय स्तनो हरि। सप्तघृत मातृका का पूजा कीजिए। चलिए पहले फूल लेके ध्यान कीजिए। श्रीर्लक्ष्मीर्धृति मेधा स्वाहा प्रज्ञा सरस्वती मांगल्य प्रपूज्यन्ते सप्तेता घृत मातरा। सप्तघृत मातृका दिव्य नमः। ध्यान पुष्पम समर्पयामि। चावल पर छोड़ दीजिए। फिर फूल ले लीजिए, दोनों कलश का ध्यान कर लीजिए। ओं दद्वायामि वरुणा वन्दमानो धासास्ते यजमानो हविर्वह्येडमानो वरुणे बुद्रसुखं समानयायु प्रमुखे अस्मिन् कलशं साङ्गं सुपरिवारं सायुधं सुशक्तकं आवाहयामि स्थापयामि पूजयामि ध्यान पुष्पं समर्पयामि। कलश पर छोड़ दिया। अब एक एक फूल वहां छोड़ते जाएंगे। चलिए फूल लेकर के सर्वप्रथम जो है श्री के ध्यान किया। ओम मनसा कामा कोचि वाचा सतमसि महि वसोनाम रूपाण्डस्य महेश्वरस्य ताम यसाह। ओम श्री नमः। श्री ध्यान पुष्पम समर्पयामि। वहाँ छोड़ दीजिए। फिर फूल ले लीजिए, लक्ष्मी जी के ध्यान कीजिए। श्री सते लक्ष्मी तपतन्याम बहोरात्रे पार्श्वे नक्षत्राणि रूपे में सिनो व्यातम महिषा निकाणम ओम महिकाणम सर्वलोकम महिकाणम। ओम लक्ष्मी नमः। ध्यान पुष्पम समर्पयामि। फूल छोड़ दीजिए। फिर फूल ले लीजिए, धृतिम के ध्यान किया। भद्रम कर्णे वेश्रणयाम देवा भद्रम पश्येमाक्षमित्राः श्रेयरंगे तुष्टवागं ससणो व्रियसे महिते वहितं यदायो। ओम धृतिम ध्यान पुष्पम समर्पयामि। फूल छोड़ दिए। फिर मेधा फूल ले लीजिए, मेधाम के ध्यान कर लिए। ओम मेधा में वरुणो दधातु मेधामग्नि प्रजापति मेधामेन्द्रस्य वायुष मेधाम धाता दधातु मे स्वाहा। मेधाय नमः। मेधा ध्यान पुष्पम समर्पयामि। फिर फूल ले लीजिए, स्वाहा के ध्यान के लिए। ओम प्राणाय स्वाहा बाणाय स्वाहा व्यानाय स्वाहा चक्षुषे स्वाहा श्रोताय स्वाहा वाचसे स्वाहा मनसे स्वाहा। ओम स्वाहाय नमः। स्वाहा ध्यान पुष्पम समर्पयामि। छोड़ दीजिए। फिर फूल ले लीजिए, प्रज्ञा के ध्यान के लिए। ओम आयम गो पृथ्वी करंद मेद संत मातरम पुरा पीतरम प्रसन्न प्रज्ञाय नमः। प्रज्ञा ध्यान पुष्पम समर्पयामि। छोड़ दीजिए। सरस्वती के ध्यान कर लिए। ओं पापका न सरस्वती बाजे भृबाजी निवति यज्ञं वसो धियायो वसो। ओं सरस्वती नमः। सरस्वती ध्यान पुष्पम समर्पयामि। चलिए अब 4 बार जल से स्नान कराइए वहाँ भी और 4 बार कलश पे भी। स्वर्गं समर्पयामि मुखे आचमनीयं समर्पयामि सर्वांगे श्राणं समर्पयामि। ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयी लक्ष्मी जातवेदो मयावह तामयावह जातवेदो लक्ष्मीमनपगामनीम् एष्यामिरण्यबिन्देयं कामश्वं पुरुषाहणम् अस्य पुरवामृतमद्यां हस्तिनाथ प्रबोधनीं श्रियं देवीमुपहवै श्रमामि देवी जुस्तां कामसोऽस्मितां प्राकारां मात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मेशितां पद्वर्णातामहं भवे श्रियं चन्द्रां प्रभासां यस्यां ज्वलन्ते श्रियं लोके देवजुष्टामुदारां तां पत्नीं शरणं प्रपद्ये लक्ष्मणास्तां तं प्रणौमि। आदित्यवर्णे तपसोऽधिजात वनस्पति विक्षोतबिल्लवः तस्य बलानि तपसा नदन्तो मायान्तरायस्य माया लक्ष्मी उपैतु मा देव सखा कृते समन्यासः प्रादर्भूतस्मि राटस्मि कृते मे दुधातु मे क्षुत्पिपासामलां ज्येष्ठाभूते लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वं निर्णुद्मे गृहात्। गन्धद्वारां दुराधर्षां नित्यभूष्टां करे षडेम् ईश्वरीं सर्वभूतानां तामिह पवे श्रियं मनसा कामाकोचे वाचा सत्मसीमहि पशूनां रूपमन्यस्य मयि श्रेयस्रतामसा कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासाय मे कुले मातरं पद्ममालिनीम् आपासिद्धि चिकलितवस्मे गृहे नीच देवी मातरं श्रियं वासाय मे कुले आद्रां पुष्पकर्णे पुष्टें पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मी जातवेदो मया आद्रां यः कर्णेष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयी लक्ष्मी जातवेदो मया तां मया वः जातवेदो लक्ष्मीमन्भगामनीं यस्यां हिरण्यबिन्द्यं गावसां पुरुषाणां या शुचिपरितो भुक्ता जुह्यादामन्वहां सुक्तं वज्रसस्यं च श्रीकामः सततं जयेत्। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। चलिए प्रसाद में हाथ लगा दिए। दो गो चढ़ाइएगा वहाँ पर, एगो देवी जी पर, एगो सामने कलश के सामने। ओं हरि ओम नाभ्यायासेदान्तरिक्षगं शेषोऽध्योः शमवृताकपृथिव्यां भूमिर्दिशा स्रोतार्थथा लोकान् कल्पयन् फलेन फलितं सर्वं त्रैलोक्यं सचराचरं तस्मा फलप्रदानेन पूर्णा सन्तु मनोरथा। भोजनान्ते आचमन्यं जलं समर्पयामि शुद्ध्यं ताम्बूलं पुङ्गीफलं दक्षिणाद्रव्यं समर्पयामि। सब में पैसा डाल दिए। हिरण्यगर्भा समृताग्रे भूत जातः पृथिव्यां देवं तस्मै देवाय विधेमः। नमस्करोमि। फूल लेके प्रार्थना कर लीजिए हाथ जोड़ के। या सा पद्मासनस्था विपुलकटितटे पद्मपत्रायताक्षे गम्भीरावर्तनाभे स्तनर्वर्णमिता शुभ्रवस्त्रोत्तरीया या लक्ष्मीर्दिव्यरूपैर्मणिगणखचिते स्नापिता हेमकुम्भे सा नित्यं पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता। यद्गत्वेन भवदेव्या पूजिता विधिमार्गतः कुर्वन्तु कार्यमखिलं निर्विघ्नेन कर्तोद्भवम्। या श्री स्वयं सुकृतिनां भवनेश्वरलक्ष्मी पापात्मनां कृतधियां हृदये स्वबुद्धे श्रद्धा सतां कुलजना प्रभव सलज्जतां तां नता सुपरिपालय देव विश्व। महालक्ष्मी नमः ध्यान्तां नमः। छोड़ दियो है। सप्तघृत मातृका देव्ये नमः प्रियंतां नमः। सुप्रसन्नो भव वरदो भव सर्वदा। जल गिरा दीजिए। मंगलम भगवान विष्णु मंगलम गरुड़जा मंगलम पुंडरीकाक्ष मंगलायस्तनो हरि। फिर फूल ले लीजिए। हाँ वो वाला जला दिए। फूल ले लीजिए, दोनों एक के साथ जला दिए। वो वाला जला दिए, वो साइड वाला, ये वाला रहने दीजिएगा। दुर्गे जी का पूजा कीजिएगा तो जला दीजिए। जोड़ के। ॐ नहि अस्वस्मदिद्यनन्यमस्मादवैश्वानररातपुरा एतारमग्ने अमेन ववृतेन धृता अमर्तवैश्वानरं क्षेत्रजित्याय देवाः। ध्यान पुष्पम समर्पयामि क्षेत्रपाल देवताभ्यो नमः। छोड़ दिए। चार बार जल से स्नान कराइए। ओं पाद्योपाद्यं समर्पयामि, हस्तोर्घं समर्पयामि, मुखे याचमन्यं समर्पयामि, सर्वांगे श्राणं समर्पयामि। पंचामृतं पंचर्ध्या सरस्वतीमपयन्तु श्रोत्रस सरस्वती पञ्चदासो देशे भवसरिता शुद्धबालः सर्वशुद्धबालो मणिबालसयास्विना श्वेता श्वेताक्षो रुद्राय पशुपते कर्णाजामाय वलिता रौद्राण भोरूपाः पाजन्या वसोः पवित्रमशेषाय च धारं वसोः पवित्रमशेषाय च धारं देवस्वा सविता पुनाथ वसोः पवित्रेण सदारेण कामदुक्षः। वस्त्रं समर्पयामि, वस्त्रोपदान्ते आचमन्यं जलं समर्पयामि, चन्दन चन्दनस्य महत्पुण्यं पवित्रं पापनाशं मापदार्थे नित्यं लक्ष्मी वसतु सर्वदा। अस्ताचसुरा श्रेष्ठा कुङ्कुमाचसुस्तामयानि विद्या भक्ता ज्ञाना परमेश्वर नमो विलमने च कवचिने च नमो वर्मणे च वर्धने च नमः सुधाय सुत्सेनाय च नमः दुदुम्बाय च न्याय च कृष्णवे नमः। ॐ काण्डात् काण्डात् पुरोरन्ते वर्षेण सतेन च। चलिए सब चढ़ गया ना। चलिए दीपक प्रज्वलित कर दीजिए। ढोंग वनस्पति रसोद्भूतो गण्डाटगण्डोतमाग्रं सर्वदेवानां धूपोऽयं प्रतिक्रियतां। चन्द्रमा मनसो जाता चक्षुः सूर्यो जायत श्रोतात् वायुः प्राणश्च मुखात् अग्निरजायत। हाथ धो लीजिए, हस्त प्रेक्षालय प्रसाद वहाँ लगा हुआ स्पर्श कर लीजिए। हरिओमानाभ्यायासेदन्तरिक्षगं शेषोद्योः समृताकृताम्भोमृदिशः श्रोत्रार्थथा लोकामकल्पयन्यः। ॐ बलेन बलितं सर्वं त्रैलोक्यं सचराचरं दशमाफलप्रदानेन पूर्णा सन्तो मनोरथा। जल गिरा दीजिए। भोजनान्ते याचमन्यं जलं सूर्यामो सुद्यं ताम्बूलं पुङ्गीफलं दक्षिणाद्रव्यं समर्पयामि। पैसा छोड़ दिए। हिरण्यगर्भा समृताग्रे भूत जाता तस्मै देवाय हविषा विधेम। नमस्करोमि। हो गया। फूल लीजिए, फूल लेकर प्रार्थना कर लीजिए। ॐ यं यं यक्षरूपं दशदिशि वदनं भूमिकं पायमानं सं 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 संहारमूर्तिशिरमुकुटजटाशेखरं चन्द्रबिम्बं दं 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 दीप्तकायं विकृतं नखमुखं चौर्धरेखाकपालम् ॐ पं पं पापनाशं प्रणत पशुपतिं क्षेत्रपालं नमामि। बं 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 वायुवेगं प्रलयपरिमितं ब्रह्मरूपं स्वरूपं खं खं खड्गहस्तं त्रिभुवननिलयं भास्करं भीमरूपं चं चं चालयन्तं चल चल चलितं चालितं भूतचक्रं मम मम मायरूपं प्रणत पशुपतिं क्षेत्रपालं नमामि। अनेन कीर्तनेन पूजेन ओं भूर्भुवस्सुः क्षेत्रपाल सहित अजरादि क्षेत्रपाल देवाः प्रियंताम नमः। वहीं छोड़ दिए, जल गिरा दिए एक बार। मंगलम भगवान विष्णु मंगलम गरुड़ध्वजा मंगलम पुंडरीकाक्ष मंगलाय स्तनो हरि। जल गिरा करके धरती को प्रणाम करके उठ जाइए। संसक्राय नमः। ॐ आवाह्यां देवी योगिनां परमेश्वरी योगाभ्यासेन सन्तुष्ट परध्यान समन्वित चतुःषष्टि समाख्याता योगिन्यो हि वरप्रदा। ॐ अपांपति चतुष्षष्टि योगिन्ये नमः। ध्यान पुष्पं समर्पयामि। ॐ वादिवाद्यं सर्व्याम स्तुरकं सर्व्याम मुखे सर्व्याम सर्वाङ्गे स्नानं समर्पयामि पञ्चामृतस्य। ॐ पञ्चनद्या सरस्वती भव्यन्तु स्रोतसा सरस्वती पंचदासो देशे वत्सरितः। फिर जल से सुधवाल सर्वसुधवाल मणिबाल श्वेता श्वेताक्षरुणसे रुद्राय वसुवते करणाजामा अवलिता रुद्रण भवरूपः पारजन्याः वसोः विद्रुणस्य सदारं वसोः विद्रुणस्य सदारं देवस्वास पिता पुनाथ वसोः विद्रेण सतधारेण सुधवा कामदुक्षः। चलिए अब ये सब चलाइए। ओम तां गंधर्वाकरं समो सोमो राजा विद्वान् मुक्षमाच मुच्यत मुक्षमाच मुच्यत स्तासुराश्रेष्ठा कुंकुमाचोषिता गृहाणां परमेश्वरे नमो विलमने च कवचने च नमो वर्मणे च वर्धने च नमः सुधाय सुसेनाय च नमो दुम्याय च अन्याय च कृष्णवे नमः काण्डात् काण्डात् पुरोरन्ते वरुखा परिसरी भानुदुर्वे प्रतिसहस्रेण शतेन च सेन्द्रं शोभनं रक्त सौभाग्यं सुवर्धनं सुबदं कामदं चैव सिन्दूरं प्रतिक्रियताम्। इत्र चढ़ा दीजिए, गुलाब जल चढ़ा दीजिए। त्र्यंबकं यजामहे सुगन्धिं सुवर्धनं अमृतात्। ओम नमः संभवाय च भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च। दीपक ओला जला दीजिए साइड वाला। ओं चंद्रमा मनसो जाता चक्रो सूरजो अजायत श्रोतार्थ प्राणस्य मुखादग्निरजायत। हाथ धो लिए, हाथ धो करके प्रसाद लगा हुआ प्रसाद चढ़ा दिए। दो नारियल। हरि ओम मानाभ्यायासेतान्तरिक्षं श्रेष्ठो समृताकृशांसस्रोतार्थो लोकं कल्पयन्यः कल्पयन्यः। एगो बीच में रख दिए। ये वाला माता का ध्यान करके सामने रख दीजिए। फलेन फलितं सर्वं ते लोकं सचराचरं तस्मा फलप्रदानेन पूर्णा संतो मनोरथ। चढ़ा दिए, जल गिरा दिए, जल गिरा दिए। भोजनान्ते आचमनं श्रमामुसुन्दं ताम्बूलं पुङ्गिफलं दक्षिणाद्रव्यं समर्पयामि। फूल ले लिए, हाथ जोड़ के प्रार्थना कीजिए चतुष्षष्टि देवी के। ओम सिंहादुत्थाय कौवादे धड़ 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 धड़ा धाममाना भवानी शत्रुणां शत्रपाते तड़ति तड़ तड़ा तो तड़यन्ते शिरांसि तेषां रक्तं पिबन्तो घुघुट घुट घुटा घोटयन्ति पिशाचान् तृप्ता तृप्ता दशन्ति खखल खल खला शाम्भवी न पुणान्तो यद्गतेन भो देव्या पूजिता विधिमार्गता कुर्वन्तु कार्यमखिलं निर्विघ्नं कृतोद्भवं चतुष्षष्टिदेविन्य प्रियन्तां नमः। मंगलं भगवान् विष्णु मंगलं गरुडध्वज मंगलं पुण्डरीकाक्ष मंगलाय स्तनो हरि। चलिए फिर फूल ले लीजिए, विष्णु भगवान के ध्यान कीजिए। ॐ शान्ताकारं भुजगसेनं पद्मनाभं सुरेश्वरं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगवृन्दानगम्यं वन्दे विष्णुपरं सर्वलोकैकनाथं। श्री विष्णवे नमः। श्री विष्णवे नमः। श्री विष्णवे नमः। उनके नीचे डाल दीजिए, देखिए यहाँ से दिया वो नहीं पर रख दीजिए। हाँ, चतुष्षष्टि के देवी जी का विष्णु भगवान के बस में रहने। फिर फूल ले लीजिए, फिर फूल लीजिए। ॐ शशाङ्कचक्रं सकरेतकुण्डलं सवेद्रवस्त्रं सरसेरुहेक्षं सहारवस्तलकौस्तुभं श्रियं नमामि विष्णु शिरसा चतुर्भुजं। श्री विष्णवे नमः। ध्यान पुष्पं समर्पयामि। अब चार बार जल यहाँ गिराइए, चार बार कलश। ॐ पाद्यवाद्यं समर्पयामि, हस्तोर्घं समर्पयामि, मुखे आचमन्यं समर्पयामि, सर्वाङ्गे स्नानं समर्पयामि। पाद्यवाद्यं समर्पयामि, हस्तोर्घं समर्पयामि, मुखे आचमन्यं समर्पयामि, सर्वाङ्गे स्नानं समर्पयामि। पंचामृत। ॐ पंचनद्या सरस्वती मुपयन्तु स्रोतसा सरस्वती पंचदा स्वदेशे वत्सरिता। ॐ त्र्यम्बकं यामे सुगन्धिं पुष्पवर्धनुर्वारुकमृतोर्मोक्षीयमामृता नमः समवाय च मुवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च। अंतरिक्षकंशेषोध्योः समृततागृध्यासोस्रोतार्थालोकां कल्व्यन्यफलेन फलितं सर्वं त्रैलोक्यं सचराचरं तस्माफलप्रदानेन पूर्णा संत मनोरथा जलगिरादीय भोजनान्ते याचमनि जलं श्रुयामसुद्यं ताम्बूलं पुङ्गिफलं दक्षिणकुचोर्दि हिरण्यगर्भाग्रे भूत जात प्रतिकासदाता ऋष्यां देवां तस्मै देवाय हविखा विधेमः। फूल ले लिए। ओम यम यम व्याक्षरोपम दिश दिशे वदनं भूमि कंपायमाणं सं सं संहारमूर्ते सरमुकुटजटाशेखरं चन्द्रबिम्बं दं दं दीप्तकरं दीप्तकायं विकृतं नखमुखं चोर्धरेखाकपालं पं पं पापनाशं प्रणत पशुपतिं क्षेत्रपालं नमामि। बं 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 वायुवेगं प्रलयं परिमितं ब्रह्मरूपं स्वरूपं खं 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 ॐ खं खं खेमतं चं च चल्याले चलितं चालितं भूतचक्रं ॐ ससङ्घचक्रं सकरेतकुण्डलं सवेद्रवस्तं सरसिरुहेक्षं सहारवस्तलकौस्तुभं श्रियं नमामि विष्णो शिरसा चतुर्भुजं। गौं बंसी विभो कृष्ण भगवान के ध्यान के लिए बंसी विभूषित करा नवनीरदावा पीताम्बरा दरुण बिंब बलादरोषा पूर्णेन्दु सौन्दर्य मुखारविन्द्र नेत्रात् कृष्णात् परं किमपि ततोऽहं न जाने कृष्ण त्वदीय पद पंकज पञ्जरान्ते अद्यैव मे विसतु मानस राजहंस प्राणान् पयान समूहे कहुवात भित्ते कंठाविधो विधो स्मरणं कुतस्ते। श्री विष्णु विनुमध्यान। एक बार जल गिरा दिए। मंगलम भगवान विश्व मंगलम गरुड़ध्वजा मंगलम पुंडरीकाक्ष मंगलायस्तनो हरि। फूल ले लीजिए, माता के ध्यान कर लिए, दुर्गा जी, लक्ष्मी जी, सरस्वती जी को। ॐ खड्गं चक्रगदेशु चापपरिघां शूलं भुसुण्डीं शिरः शङ्खं सन्दधतीं करस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्वधुतिमाशपाददशकां सेवे महाकालिकां यामास्तस्तपिते हरो कमलजो हन्तो मधुं कैटभं सकपरशुं गदेशु कुलिशं पद्मं धनुकुण्डिकां दण्डां शक्तिमसीं च चर्मजलजां घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददति हस्ते प्रसन्नानना सेवे सर्वे मवर्णिः महालक्ष्मी सरोजस्थिता घण्टाशूलहलानि शङ्खमुसले चक्रं धनुसायकं हस्तार्धर्यदतिं धनास्तविलस चेष्टामशूलप्रभां गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महा पुरवामत्र सरस्वती मनुभजे शम्भादिदैत्यार्दिनं महाकाली महालक्ष्मी माँ सरस्वती नमः त्रिगुणात्मकाय नमः त्रिपुर सुंदरी नमः। ध्यान पुष्पं समर्पयामि। बीच में छोड़ दिए। देवी सुरेश्वरी भगवती गंगे त्रिभुवन तारिणे तरल तरंगे शंकर मौलि बिहारिणि विमले मम मतिरास्तव तव पद कमले भागीरथी सुखदायिनी मातस् जल महिमा निगमे ख्यात नाहम जाने तव महिमानं पाहि कृपामयी माम ज्ञानम। अवीरं जुगुलालं जोजुवदन्द्रमे च वीरनाच्युत देवता शांति प्रियक्ष में सुंदरम सोमरक्तं सौभाग्यं सुखवर्धं सुखदं कामदं चैव सुंदरं प्रतिक्रियताम्। नमः शिवाय च शिवतराय च नमः त्र्यम्बकं जामे सुगन्धि पुष्पवर्धन बन्धात् मृत्योर्मुक्षीयमामृतात्। धूपोऽयं प्रतिगृहीतां चन्द्रमा मनसो जातः जगजो सूर्यो जायत स्रोतार्थिवास्प्राणश मुखादग्निरजायत। ओं दुर्गे श्रुता हर्षभीतिं सेजन्तो स्वस्ते श्रुता मतिमतिं शुभां ददासि दारिद्र्यदुःखवै हारिणिका तदन्या सर्वोपकारकरणाय सदार्जिता। ओं मातस्त्वदीयचरणो मनसा स्मरामि मातस्त्वदीयचरणो वचसा स्मरामि मातस्त्वदीयचरणो शिरसा नमामि मातस्तदीयचरणौ शरणं प्रपद्ये। वामवती दुर्गादेव्यै नमः। प्रियन्तां नमः। सुप्रसन्नो भव भरतो भव सर्वदा। प्रेम से बोलिए अम्बे मातो की जय, शेरावाली माता की जय, लक्ष्मी माता की जय, सरस्वती माता की जय। एक बार जल गिरा दिए। मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलाय स्तनो हरि। फूल लेके शंकर जी के ध्यान कर लीजिए। ॐ कंठे यस विराजते हैं गरलम शिरसे च मंदाकिनी वामांगे गिरिराज राजतनया जाया भवानी सती नंदे स्कंदगणाधिराज सहितं श्री विश्वनाथं प्रभो काशी मंदिर संस्थितोऽखिल गौरं ध्येयं सदा मङ्गलम्। आसितगिरिसमस्या कज्ज्वलं सिन्धुपत्रे सुरतर्वरशाखा लेखनी पत्रमुर्वी लिखत यदि गृहीत्वा शारदा सर्वकालं तदपि गुणानामीश पारं नयाति। नमः पार्वतीपते नमः। ध्यान पुष्पं समर्पयामि। छोड़ दी। ओम प्रतिष्ठा। चावल छोड़ दिए ना, 4 बार जल से स्नान कराइए बाबा को। ओम वादे वाद्यं सर्व्यामि हस्तोर्घं सर्व्याम मुखे आचमनीयं सर्व्यामि सर्वांगे स्नानं समर्पयामि। पंचामृत सचरादियं पंचनद्यः सरस्वतीमपयन्तु स्रोतसः सरस्वती पंचदासो देशे भत्सरितः। ओम सुतबालः सर्वसुतबालो मणिबालस्तास्विनाः श्वेतः श्वेताक्षोरुस्ते रुद्राय वसुवतये करुणाजमावलिप्ता रौद्रान्मोरूपाः पार्जन्याः। हरे ओम गणानां त्वा गणपति गुंगवामहे प्रियाणां त्वा प्रियपति गुंगवामहे निधीनां त्वा निधिपति गुंगवाम ममाहं जानि कृपतं मा तमजासि कृपतं मा गायत्रे त्रिष्टु नभवतो तैकवे नमः। बाहुभ्यामुदते नमः। याते रुद्रशिवाधनुर्घोरा पापकासनीतयान सन्त्वा सन्तमया गिरिसन्ता विजाकसे यामि कों गिरिसन्तस्ते शिवाङ्गे रुद्रकं कुर्माहि कंसेः पुरुषं जगता शिवेन वचसा त्वा गिरिसा चावदामसे स्थानसर्विक्षिकं सुमनाय सत्या देवोचत दिवक्ता प्रथमो देव्यो विककाय सर्वाञ्जान् भयान् सर्वादयात धान्यो धराते पराशवाय सहस्रामृतं सुमङ्गला जे जैन कं रुद्रावितो दर्शसा सादृशो वैकाकं सोयो वसुवति नीलगिरिवो विलोहिता उदयनं गोपादृशन्नर्जा सरियो मिडियाति नमोऽस्तु नीलगिरिवाय सहस्राक्षाय मिडुते थोय सद्वाणं हन्तेभ्यो करन्नमः परमोक्षधनं राग्निर्जामाया सदया पराता भगवो वा बीजन्तनो कपर्दिनो विशल्यो बाणवा उतायन सनापृशया प्रभुजा प्रीतिधन पुनोहित तस्मार्थकुमारस्वेने देहि तं मायव तथन सुखं सदन शल्याना मुखा शिवो न सुमना वा नमस्यायुधाया नाथा किस्मे वा व्यामुतेन मवाव्यां धनवने मानो महातमत मानोर्मकं मानो सन्तं मानो छिदं मानो विधि पितरं मोतमातरं मान प्रियास्तन्नो रुद्रीखा मानसोके तनय मानो वायुक मानो गोक मानो स्वेग्रीखा मानो वीरांद्र वामनो बदनमंता सदमित्वा हवामहे। मुंह बंद करके दृष्टि डाल दिए। हर हर महादेव शंभो। बस फिर जल से स्नान कर। ओं सदबाल सर्वसदबाल मणिबाल श्रेयास्विना श्वेता श्वेताक्षरण से रुद्राय वसुपते करणाजामावृता रुद्रानुभवरूपाः पार्जन्याः। फिर पंचामृत पंचनदया सरस्वतीमपयन्तु स्रोतसा सरस्वती पंचदासो देशे वत्सरितः। पंचामृतान् समर्पयामि। बालो मणिबालस्तास्विना श्वेता श्वेताक्षरुते रुद्राय वसुपते कर्णाजामावलिप्ता रुद्रानुभवरूपाः पार्जन्याः। धारं वसो पवित्रं सहस्रधारं देवस्त्वा सविता पुनातु वसो पवित्रेण धारेण वा कामदुःखाः। ओम तां गंधर्वा खनस्वामीन्द्र बृहस्पते त्वामुखते स्वमो राजा विद्वान लक्ष्मणादमुच्यता। ओम अवीरं च गुलालं च छवचन्दनमेव च वीरेणार्च्युतो देवायतास्तान्ते प्रयच्छ मे। ओम मुखते प्रथमोद्भं सवते प्रसुभरे स्वैवसेत्वरे विरुद्धपारजलवः पुष्पं मालं समर्पयामि। दुर्वांकुरानोम कांडात् कांडात् परोहन्ते पुरुषपरे एवानो दुर्व्यवृतं शास्त्रेण तेन च। ओम अक्षान्नमी मदन्त प्रियाधोकतस्थो सुभानुप्राणविष्ठ्यामति ज्योतिर्मिन्द्र ते हरे। ओम चन्द्रमा मनसो जात चोहो सूर्यो अजायत श्रोत्राद् वायुस्य प्राणस्य मुखात् जायत धूपदीपान्त्यात्मन्यं जलं समर्पयामि नवेद। ओम नाभ्यासीतन्तर्षगुंसे श्लोत्योः समर्ताभ्यां ओमृता श्रोत्रार्था लोका कल्पयन्ना निवेदं निवेदं निवेदान्ते आचमनं जलं समर्पयामि। ओम प्राणाय स्वं पानाय स्वं व्यानाय स्वं समानाय स्वं दानाय स्वं मध्ये मध्ये पानाय जलं समर्पयामि। उत्तराभोजनं समर्पयामि। करोद्वर्तनाथ चन्दनं ओम अगुंजनाथ अगुंजो प्रचेतां परुका परो गन्धस्ते सोमतवदाय स्वच्युतः करोद्वर्तनाथ चन्दनं समर्पयामि। ओम त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मर्वारुगबन्धनामृतमुक्षि यमामृतातमुक्षुद्धर्ते ज्वलतामूलम्। ओम जद्गुरुखेडाभिका देवात् नमदन पद सन्तोषासिता जङ्घ्रिक्ष्मैत्मं सर्वभवे। ओम वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे वसुनापतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दं प्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। करचरण कृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं वीतं वेतं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्री महादेव शंभो। नमः पार्वतीपते नमः। ध्यान हर हर महादेव। ऊपर चढ़ा दे, ऊपर रख दे बस। हम नीचे जल गिरा करके एक बार संसक्रायण में बोल के उठ जाएंगे। अब आरती प्रज्वलित करेगा, माला मंगा दी है वो सबको डाल दीजिए। ओं ज्वालामालिन्दे नमः रत्नसारे नमः चन्द्रमा मनसो जाता चक्षुः सूर्यो जायत श्रोत्रात् प्राणस्य मुखादग्निराजायत। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। जय अम्बे गौरी मैया जय श्यामा गौरी मैया जय आनंद करनी मैया जय संकट हरनी। तुमको निस दिन ध्यावत मैया जी को सदा मनावत हरि ब्रह्मा शिवरी। ओं जय अम्बे गौरी मांग सिंदूर विराजत टेको मृग मद को मैया टेको मृग मद को ओ जल से दो नैना निर्मल से दो नैना चंद्रवदननी को। जय अम्बे गौरी कनक समान कलेवर रक्तांबर राज मैया रक्तांबर राजे रक्त पुष्प गल माला लाल फूल गल माला कंठन पर साजे। ओम जय अम्बे गौरी के हरि वाहन राजत खड़ग खपरधारी मैया खड़ग खपरधारी। सुर नर मुनि जन सेवत सुर नर मुनि जन सेवत तिनके दुख हारी। ओम जय अम्बे गौरी कानन कुंडल शोभित नासाग्रे मोती मैया नासाग्रे मोती। कोटि के चंद्र दिवाकर कोटि के सूर्य प्रभाकर समराजत ज्योति। ओम जय अम्बे गौरी सोमनि सोम विदारे महिषासुर घाती मैया महिषासुर घाती। धूम्र विलोचन नैना मधुर विलोचन नैना निस दिन मद माती। ओम जय अम्बे गौरी चंड मुंड संगारे सोनित बीज हरे मैया सोनित बीज हरे। मधुकैटभ दो मारे मधुकैटभ दो मारे सुर भयहीन करे। ओम जय अम्बे गौरी ब्रह्मानी रुद्रानी तुम कमला रानी मैया तुम कमला रानी। आगम निगम बखानी वेद पुराण बखानी तुम शिव पटरानी। ओम जय अम्बे गौरी 64 योग निगावत नृत्य करत भैरो मैया नृत्य करत भैरो। बाजत ताल मृदंगा बाजत ढोल मृदंगा और बाजत डमरू। ओम जय अम्बे गौरी तुम ही जग की माता तुम ही हो भरता मैया तुम ही हो भरता। भक्तन के दुख हरता भक्तन के कष्ट हरता सुख संपत्ति करता। ओम जय अम्बे गौरी भुजा। आचार्य अति शोभित बर मुद्राधारी मैया बर मुद्राधारी मन वांछित फल पावत मन इच्छा फल पावत सेवत नर नारी। ओम जय अम्बे गौरी कंचन थाल विराजत अगर कपूर बाती मैया अगर दीप बाती। श्री माल के तुम राजत श्री मंडल में विराजत नगर कोटि में विराजत कोटि रतन ज्योति। ओम जय अम्बे गौ मायम्बे जी की आरती जो कोई नर गावे मैया प्रेम सहित गावे। कहत शिवानंद स्वामी मन भजत हरि हर स्वामी मन वांछित फल पावे। ओम जय अम्बे गौरी ओम जय अम्बे गौरी मैया जय श्यामा गौरी मैया जय आनंद करनी मैया जय संकट हरनी मैया जय रिद्धि सिद्धि करनी मैया जय लक्ष्मी भरनी मैया जय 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 करनी। तुमको निस दिन ध्यावत मैया जी को सदा मनावत हरि ब्रह्मा शिवरी। ओम जय अम्बे गौरी। कर्पूर गौरम करुणावतारं संसार सारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणे नमोस्तुते। शरणागतिनार्थ परित्रायण परायणे सर्वस्यात्यरे देवे नारायणी नमोस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयस्रायणो देवी दुर्गे देवी नमोस्तुते। नीचे रख के जल गिरा दिए 3 बार। देवादिवंदनम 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 3 बार गिराइए। हरि ओम जगने जगमजंत देवा सानि धर्माणि प्रथमान्य सन्यो ते हनाकं महिमानः सचन्द्र यत्र पूर्वे साध्याः सन्ति देवा। हरि ओम राजाधिराजाय वृषाय साणे नमो वयं वैश्रवणाय कुर्महे समे कामान काम कामाय मह्यं कामेश्वरो वैश्रवणो दधातु कुबेराय वैश्रवणाय महाराजाधिराय नमः। सुमन सुगंधित पोष्वहे सुमन सुबोध सुजान पुष्पांजलि अर्पण करो हे मातु करो स्वीकार। त्वमेव माता च पिता त्वमेव त्वमेव बन्धो च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। पावोहं पापकर्माहं पापात्मा पाप संभवात्राय मां पुण्डरीकाक्ष सर्वापरोर्य मन्त्रिणं क्रियायण भक्तेन सुरेश्वरं यद्भूता मया देव परिपूर्णं तदस्मै दक्षिणं पदभ्रष्टं मात्राहीनं च यद्वेतस्क्षमतां देव प्रसीद परमेश्वरि। गतं दुःखं गतं पापं गतं दारिद्र्यमेव च आगता सुख संपत्ति पुण्योऽहं तव दर्शनात्। घूर जाइए तीन परिक्रमा कर ली। प्रचरन्तु कृकांस्थानि खङ्गनिते खागं सद्र्योनिवे धनवानि तनमसि यानि कानि जो वाणि जन्मान्तर्गतानि तानि तानि विनश्यन्ति प्रदक्षिणां पदे पदे। माथा जोगा पड़ा कर दिया। बोली अम्बे मातु की, शेरा वाली माता की, साचे दरबार की, आज के आनंद की, भक्त और भगवान की, धर्म की, धर्म की, अधर्म का, प्राणियों में सद्भावना हो, विश्व का कल्याण हो, विश्व का कल्याण हो, गौ माता की रक्षा हो, गौ माता की, सत सनातन धर्म की, आज के आनंद की। हर हर महादेव, जय जय श्री राधे श्याम।